परब्रह्मयोगः अर्जुनोवाच किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम हरिभूतं च किं प्रोक्तं हरिदैवं किमुच्यते किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम हरिभूतं च किं प्रोक्तं हरिदैवं किमुच्यते कथं प्रोक्त देहे श्रीमधुसूदन प्रयाणकाले च कथं ज्ञेयो लीलात्मभिः भगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरो विसर्गकर्मसंहितः हरिभूतं शरो भावः पुरुषस्यादिदैवतं हरियज्ञो देहे देहभृताम्बर अन्तकाले च मामेव स्मरन्त्वा कलेवरं यः प्रयाति सम्भावं यातिनास्त्यस्य संशयः यज्ञं याति नरभावं यजत्यन्ते कलेवरं अन्तमेवेति कौन्तेय तदा तद्भावभावः तस्मात् सर्वेषु कालेषु मामनुस्मरयुज्य च मय्यर्पितमनोबुद्धिः मामे वरिष्ठस्य संशयः अज्ञानो विमुक्तेन एतदानामि स्वामिना परमपुरुषं दिव्यं शास्त्रानुचिन्तयन् कविं पुराणमनुशासितारम् अनोरणीयां समनुस्मरेभ्यः प्रथमस्य साधारणमसिद्धरूपम् आदित्यवर्णं तमसर्वदताप्रयाणकाले मनसा चलेन भक्त्या युक्तो योगबलेन चैव उभयोर्मध्ये प्राणमावेश सम्यक् सतं परं पुरुषं वैति दिव्यं यदक्षरं वेदविदो वदन्ति विषयैर्यजतो विचरागाः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोहृतिनिरुध्य च मूढ्याधायासन प्राणम् आस्थितो योगधारणम् ओमित्येकाक्षरं ब्रह्म व्याहरन्मामनुस्मरन् यः प्रयाति गजगञ्जेहं स याति परमां गतिम् अनन्यदेता सततं यो मां स्मरति विघ्नसः तस्याहं सुलभपार्थ नित्ययुक्तस्य योगिनः मामुपेत पुनर्जन्म दुःखालयं शाश्वतं नाप्नुवन्ति महात्मनः संसिद्धिं परमां गताः ब्रह्मभुवनान् लोकाः पुनरावर्तिनोऽर्जुन मामुपेति कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहर्यब्रह्मणो विदुः रात्रिं युगसहस्रान्तं केहो रात्रविदो जनाः यज्ञागन्तयः सर्वाः प्रबन्धरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंयते भूतग्रामसहेवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे वशपाद प्रभवत्यः रागमे मनस्तस्मात् भावोऽन्यो व्यक्तो व्यक्तात् सनातनः यस्य सर्वेषु भूतेषु नस्य सुननमिष्यति अव्यक्तोऽक्षर इत्युक्तः तमाहुः परमां गतिं यं प्राप्य न निवर्तन्ते तद्धामपरमं मम पुरुषस्य परः पात्र भक्त्या लभ्यस्त्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततं यत्काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयातायान्तितं कालं वक्ष्यामि भरतर्षभा अन्तिज्योतिरः शुक्रः षण्मासा उत्तरायणं ततः प्रयाता गच्छन्ति ब्रह्मविदो जनाः रात्रि तदा वृषः षण्मासा दक्षिणायनं तत्र चान्द्रमसं ज्योतिः योगी प्राप्य विवर्तते कृष्णे गतीयेते यदर्चाकृते मते एकया जनावृत्तिम् अन्यया वर्तते योगिना तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत्पुण्यफलं प्रदिष्टम् अर्थेति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम् वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत्पुण्यफलं प्रदिष्टम् अर्थेति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरपरब्रह्मयोगो नाम अष्टमोऽध्यायः।